श्रीगणेशाय नमः। श्रीकृष्णाय नमः। श्रीकृष्णलीलाविंशतिकास्तोत्रम्। अरूपभूतोऽपि सुरूपधारिणे भूभारसंसारसुचारुकारिणे भक्तान् सदानन्दरसप्रदायिने नमोऽस्तु कृष्णाय सुबालरूपिणे। भूम्यां यदा भारविवर्धते महान् भूदेवी दुःखेन प्रपीडितासीत् रुरोदधातुः निकटेव गत्वा मां पाहि देवेश जगन्निवास। तां रुदतीं दीनमतीतदुःखितां दृष्ट्वा च वेधा गतवान् पयोनिधिं। तत्रातिदिव्यं पुरुषस्य सूक्तं जपन् परब्रह्महरिं समीडितः। तदा सुसूक्ष्मं गगनेरितं वचो श्रुत्वाथ वेदातमवर्णयच्च। श्रुतं मया ब्रह्ममयीं सुवाणीं दुःखस्य नाशं भवतेव शीघ्रम्। ईशेन पूर्वं कृतवान्नुपायं कृष्णावतारो हि ब्रजे भविष्यति। गृह्णान्तु जन्मान् ब्रजवासिनां गृहे तत्रैव कृष्णस्य सुदर्शनं भवेत्। अजस्य वाक्यं श्रवणेन देवा अतिप्रसन्ना अगमन् ब्रजं ते। देवा हि सर्वे ब्रजवासिनो जनाः जानीहि राजन् इति निश्चयं मे। तदैव सर्वे ब्रजवासिनां गृहे देवादिगोपालसुबालका भवन्। तेषां तु देवी ब्रजगोपिका भवन्। तत्र कृष्णस्य अनन्यदासिकाः स्वभक्तवृन्दाय प्रमोदनार्थं साक्षात् परब्रह्म सुजात गोकुले। तदा बभूवाति सुमङ्गलामहि साक्षात् हि वैकुण्ठसमाधरित्री। सानन्द सर्वं ब्रजमण्डले भूत् कंसस्य सन्ताप सदा हि भूतले। जन्मक्षयोगे वसुदेव देवकी समाश्रयित्वा भगवान् सुजायतः। सा योगमायापि सदा परायणा कृष्णाय नेतुं कृतवान्नुपायं। नीत्वा थतां गोकुलनन्दपत्न्या निधाय कृष्णं हि सुयोगमाया। नीतं गता कंसपुरीरुरोध दूतेन सन्देशश्रुते तु कंसः। भयादधावच्च विमुक्तकेशः स्खन्पतन्वा गतवान् स्वस्वन्तिके। तां बालिकां योगमयीं सुमायां हस्तौ गृहीत्वा कृतवान् प्रताडनं। सा तस्य हस्तात् समगादिवाम्बरे। जगाद कंसाय शृणुष्व दुर्मते पुरैव जातः तव मृत्युबालकः।
हिंसा त्यज मा कुरु पापदुष्टः सा दिव्यदेहाष्टभुजा भवानी गतासु विन्ध्याचलवासिनी भूत् श्रीकृष्णजन्मोत्सवनन्दगोकुले बभूव सर्वत्र समस्तमण्डले तत्रैव गोपीजनगोपशङ्कुले हर्षातिरेकेण सुगामचक्रिरे श्रीदेवकी पालितगर्भमध्ये यशोदयालालितबाल्ये क्रोडे श्रीराधिकालिङ्गितयौवनेऽपि गोपाङ्गनानां रमयञ्चकार श्रीकृष्णचन्द्रेण सुपालिते व्रजे गावश्च गोपाश्च सदा प्रसन्ना सुखं सदाश्वानुभवं विकुर्वन् कृष्णं सदा वाञ्छितदं प्रपन्नाः कारागृहे जन्म व्रजे च वासः गोचारणं याति करोति रासः कंसाय लोके महतः सुत्रासः तथापि कृष्ण कुरुते सुहासः दैत्यान् सदा हि प्रकरोति नासः भक्ताय सानन्द करोति वासः कालं विनाशाय प्रचण्डहासः वाञ्छामि मां देहि स्वभक्तिदास्यः माधुर्यराशिरसदः सदासि गोपीश विश्वेश ब्रजेश कृष्णः जपामि नित्यं प्रणमामि नित्यं मामुद्धरासु सततं नमामि हे कृष्ण मामुद्धर दीनबन्धो भवाग्नितापेन सुदारुणेन तप्तोऽस्मि नित्यं शरणं विदेहि नमामि नित्यं भवभोक्तिहेतुं वंशीवादनशीलाय कृष्णाय परमात्मने वृषभानुसुतास्कन्धे न्यस्तहस्ताय ते नमः रूपभूतोऽपि सुरूपधारिणे भूभारसंसारसुचारुकारिणे भक्तान् सदानन्दरसप्रदायिने नमोऽस्तु कृष्णाय सुबालरूपिणे भूम्यां यदा भारविवर्धते महान् भूदेवी दुःखेन प्रपीडितासीत् रुरोदधातुः निकटेव गत्वा मां पाहि देवेश जगन्निवास तां रुदतीं दीनमतीतदुःखितां दृष्ट्वा च वेधा गतवान् पयोनिधिं तत्रातिदिव्यं पुरुषस्य सूक्तं जपन् परब्रह्महरिं समीडितः तदा सुसूक्ष्मं गगनेरितं वचो श्रुत्वाथ वेदातमवर्णयच्च श्रुतं मया ब्रह्ममयीं सुवाणीं दुःखस्य नाशं भवतेव शीघ्रम् ईशेन पूर्वं कृतवान्नुपायं कृष्णावतारो हि ब्रजे भविष्यति गृह्णान्तु जन्मान् ब्रजवासिनां गृहे तत्रैव कृष्णस्य सुदर्शनं भवेत् अजस्य वाक्यं श्रवणेन देवा अतिप्रसन्ना अगमन् ब्रजं ते देवा हि सर्वे
ब्रजवासिनो जनाः जानीहि राजन् इति निश्चयं मे तदैव सर्वे ब्रजवासिनां गृहे देवादिगोपालसुबालका भवन् तेषां तु देवी ब्रजगोपिका भवन् तातत्र कृष्णस्य अनन्यदासिकाः स्वभक्तवृन्दाय प्रमोदनार्थं साक्षात् परब्रह्म सुजात गोकुले तदा बभूवाति सुमङ्गलामहि साक्षात् हि वैकुण्ठसमाधरित्री सानन्द सर्वं ब्रजमण्डलेऽभूत् कंसस्य सन्ताप सदा हि भूतले जन्मक्षयोगे वसुदेवदेवकी समाश्रयित्वा भगवान् सुजायतः सा योगमायापि सदा परायणा कृष्णाय नेतुं कृतवान्नुपायं नीत्वा थतां गोकुलनन्दपत्न्या निधाय कृष्णं हि सुयोगमाया नीतं गता कंसपुरीरुरोध दूतेन सन्देशश्रुते तु कंसः भयात् अधावच्च विमुक्तकेशः स्खन्पतन्वा गतवान् स्वस्वन्तिके तां बालिकां योगमयीं सुमायां हस्तौ गृहीत्वा कृतवान् प्रताडनं सा तस्य हस्तात् समगादिवाम्बरे जगाद कंसाय शृणुष्व दुर्मते पुरैव जातः तव मृत्युबालकः हिंसा त्यज मा कुरु पापदुष्टः सा दिव्यदेहाष्टभुजा भवानी गतासु विन्ध्याचलवासिनीभूत् श्रीकृष्णजन्मोत्सवनन्दगोकुले बभूव सर्वत्र समस्तमण्डले तत्रैव गोपी जनगोपशङ्कुले हर्षातिरेकेण सुगामचक्रिरे श्रीदेवकी पालितगर्भमध्ये यशोदयालालितबाल्ये क्रोडे श्रीराधिकालिङ्गितयौवनेऽपि गोपाङ्गनानां रमयञ्चकार श्रीकृष्णचन्द्रेण सुपालिते व्रजे गावश्च गोपाश्च सदा प्रसन्ना सुखं सदाश्वानुभवं विकुर्वन् कृष्णं सदा वाञ्छितदं प्रपन्नाः कारागृहे जन्म व्रजे च वासः गोचारणं याति करोति रासः कंसाय लोके महतः सुत्रासः तथापि कृष्ण कुरुते सुहासः दैत्यान् सदा हि प्रकरोति नासः भक्ताय सानन्द करोति वासः कालं विनाशाय प्रचण्डहासः वाञ्छामि मां देहि स्वभक्तिदास्यः माधुर्यराशिरसदः सदासि गोपीश विश्वेश ब्रजेश कृष्णः जपामि नित्यं प्रणमामि नित्यं मामुद्धरासु सततं नमामि हे कृष्ण मामुद्धर दीनबन्धो भवाग्नितापेन सुदारुणेन तप्तोऽस्मि नित्यं शरणं विदेहि
नमामि नित्यं भवभोक्तिहेतुं वंशीवादनशीलाय कृष्णाय परमात्मने वृषभानुसुतास्कन्धे न्यस्तहस्ताय ते नमः। रूपभूतोऽपि सुरूपधारिणे भूभारसंसारसुचारुकारिणे भक्तान् सदानन्दरसप्रदायिने नमोऽस्तु कृष्णाय सुबालरूपिणे। भूम्यां यदा भारविवर्धते महान् भूदेवी दुःखेन प्रपीडितासीत् रुरोदधातुः निकटेव गत्वा मां पाहि देवेश जगन्निवास। तां रुदतीं दीनमतीतदुःखितां दृष्ट्वा च वेधा गतवान् पयोनिधिं तत्रातिदिव्यं पुरुषस्य सूक्तं जपन् परब्रह्महरिं समीडितः तदा सुसूक्ष्मं गगनेरितं वचो श्रुत्वाथ वेदातमवर्णयच्च श्रुतं मया ब्रह्ममयीं सुवाणीं दुःखस्य नाशं भवतेव शीघ्रम् ईशेन पूर्वं कृतवान्नुपायं कृष्णावतारो हि ब्रजे भविष्यति। गृह्णान्तु जन्मान् ब्रजवासिनां गृहे तत्रैव कृष्णस्य सुदर्शनं भवेत्। अजस्य वाक्यं श्रवणेन देवा अतिप्रसन्ना अगमन् ब्रजं ते देवा हि सर्वे ब्रजवासिनो जनाः जानीहि राजन् इति निश्चयं मे। तदैव सर्वे ब्रजवासिनां गृहे देवादिगोपालसुबालका भवन् तेषां तु देवी ब्रजगोपिका भवन् तत्र कृष्णस्य अनन्यदासिकाः स्वभक्तवृन्दाय प्रमोदनार्थं साक्षात् परब्रह्म सुजात गोकुले तदा बभूवाति सुमङ्गलामहि साक्षात् हि वैकुण्ठसमाधरित्री सानन्द सर्वं ब्रजमण्डले भूत् कंसस्य सन्ताप सदा हि भूतले जन्मक्षयोगे वसुदेव देवकी समाश्रयित्वा भगवान् सुजायतः सा योगमायापि सदा परायणा कृष्णाय नेतुं कृतवान्नुपायं नीत्वा थतां गोकुलनन्दपत्न्या निधाय कृष्णं हि सुयोगमाया नीतं गता कंसपुरीरुरोध दूतेन सन्देशश्रुते तु कंसः भयात् अधावच्च विमुक्तकेशः स्खन्पतन्वा गतवान् स्वस्वन्तिके तां बालिकां योगमयीं सुमायां हस्तौ गृहीत्वा कृतवान् प्रताडनं सा तस्य हस्तात् समगादिवाम्बरे जगाद कंसाय शृणुष्व दुर्मते पुरैव जातः
तव मृत्युबालकः हिंसा त्यज मा कुरु पापदुष्टः सा दिव्यदेहाष्टभुजा भवानी गतासु विन्ध्याचलवासिनी भूत् श्रीकृष्णजन्मोत्सवनन्दगोकुले बभूव सर्वत्र समस्तमण्डले तत्रैव गोपीजनगोपशङ्कुले हर्षातिरेकेण सुगामचक्रिरे श्रीदेवकी पालितगर्भमध्ये यशोदयालालितबाल्ये क्रोडे श्रीराधिकालिङ्गितयौवनेऽपि गोपाङ्गनानां रमयञ्चकार श्रीकृष्णचन्द्रेण सुपालिते व्रजे गावश्च गोपाश्च सदा प्रसन्ना सुखं सदाश्वानुभवं विकुर्वन् कृष्णं सदा वाञ्छितदं प्रपन्नाः कारागृहे जन्म व्रजे च वासः गोचारणं याति करोति रासः कंसाय लोके महतः सुत्रासः तथापि कृष्ण कुरुते सुहासः दैत्यान् सदा हि प्रकरोति नासः भक्ताय सानन्द करोति वासः कालं विनाशाय प्रचण्डहासः वाञ्छामि मां देहि स्वभक्तिदास्यः माधुर्यराशिरसदः सदासि गोपीश विश्वेश ब्रजेश कृष्णः जपामि नित्यं प्रणमामि नित्यं मामुद्धरासु सततं नमामि हे कृष्ण मामुद्धर दीनबन्धो भवाग्नितापेन सुदारुणेन तप्तोऽस्मि नित्यं शरणं विदेहि नमामि नित्यं भवभोक्तिहेतुं वंशीवादनशीलाय कृष्णाय परमात्मने वृषभानुसुतास्कन्धे न्यस्तहस्ताय ते नमः।